अस्माभिः पूर्वं उकालोज्ज्रस्व दीर्घपुलुतः इति सूत्रं पठितमस्ति। उकालः अच् ह्रस्वसंज्ञः स्यात्, उकालः अच् दीर्घसंज्ञः स्यात्, उकालः अच् पुलुत संज्ञः स्यात् इति सूत्रार्थः अस्माभिः पठितः अस्ति। उकालः अस्य अर्थः अस्ति उकार, उकाल सदृशकालः। एवम् उकालः इत्यस्य कः अर्थः? उकाल सदृशकालः, उकाल सदृशकालः इत्यर्थः। उ इत्यस्य कालः कः अस्ति? उ इत्यस्य कालः अस्ति एकमात्रा। एवं च एकमात्रा कालः यः अच् भवति सः अच् ह्रस्वसंज्ञः भवति। द्विमात्रा कालः यः अच् भवति सः दीर्घसंज्ञः भवति। त्रिमात्रा कालः यः अच् सः पुलुत संज्ञः भवति। एवं ततश्च आ ई उ रि लृ एते पञ्चवर्णाः ह्रस्वसंज्ञाः सन्ति। ए ऐ ओ औ एतेषां ह्रस्वसंज्ञा न भवति, कारणम् एकारः उकालः नास्ति। उकालः नास्ति नाम उकालसदृशकालः नास्ति। एकारस्य कालः एकमात्रा नास्ति, द्विमात्रा कालः अस्ति एकारः ऐकारः। एवं तस्मात् नव अजवर्णाः सन्ति, तेषु पञ्चानां ह्रस्वसंज्ञा भवति, चतुर्णां च ह्रस्वसंज्ञा न भवति। पुनः उकालः अच् दीर्घसंज्ञः स्यात्, अर्थात् द्विमात्रा कालः यः अच् अस्ति सः दीर्घसंज्ञः भवति। द्विमात्रा कालः अच् आ ई उ रि लृ लृ नास्ति, ए ऐ ओ औ एते अष्टवर्णाः सन्ति, एतेषां दीर्घसंज्ञा भवति। लृकारस्य दीर्घसंज्ञा न भवति, लृकारः उकालः नास्ति। नाम द्विमात्रा कालः लृकारस्य न भवति। तस्मात् लृकारस्य दीर्घसंज्ञा न भवति। पञ्च ह्रस्वसंज्ञाः सन्ति, अष्टौ दीर्घसंज्ञाः सन्ति। ततः परम् उकालः अच् पुलुतसंज्ञः स्यात्, अर्थात् त्रिमात्रा कालः यः अच् अस्ति सः पुलुतसंज्ञः भवति। त्रिमात्रा कालः अच् आ ई उ रि लृ ए ओ ऐ औ एते नव अजवर्णाः सन्ति, समेषामपि कालः त्रिमात्रा कालः अस्ति, तस्मात् पुलुत्संज्ञकाः नववर्णाः सन्ति।
आ इ उ रि लृ ए ओ ऐ औ एते नववर्णाः सन्ति, एतेषां पुलुत् संज्ञा भवति। एवं च पञ्चवर्णाः ह्रस्वसंज्ञाः सन्ति, अष्टौ वर्णाः दीर्घसंज्ञाः सन्ति, नववर्णाः पुलुत् संज्ञाः सन्ति। एवं व्यवस्था अस्ति। तत्र ह्रस्वस्य लेखनचिह्नम् अस्ति, दीर्घस्य लेखनार्थमपि वर्णः अस्ति, किन्तु पुलुतस्य कृते तथा कापि व्यवस्था नास्ति। एवम् अयं ह्रस्वः अस्ति, पुनः अयं दीर्घः अस्ति, अयं वर्णः ह्रस्वः अस्ति, अयं दीर्घः अस्ति, अयं ह्रस्वः अस्ति, अयं दीर्घः अस्ति, रि पुनः लृ, ततः परं लृ ह्रस्वः अस्ति, दीर्घः नास्ति, अयं ह्रस्वः नैव। एवं पञ्चवर्णाः सन्ति, पुनः एते दीर्घाः एव सन्ति, ए ऐ ओ पुनः औ। तेषां दीर्घाः एव अस्ति। तदनन्तरम् एवं पुलुतस्य कृते किमपि चिह्नं नास्ति, पुलुतस्य केवलम् उच्चारणे एव प्रतीतिः भवति, तथा पुलुतस्य लेखनं न भवति। पुलुतस्य तु उच्चारणे तु प्रतीतिः भवति, किन्तु लेखनार्थं किमपि वर्णान्तरं तथा कल्पितं नास्ति। हा, तत् तद् उच्यते। अतः कदाचित् प्रश्नः भवति, कथं पुलुतं लिखामः, ह्रस्वात् परं थ्रि इति लिखामः, दीर्घात् परं थ्रि इति लिखामः वा? संख्या दीयते, तर्हि एवं ह्रस्वः लेख्यः अथवा एवं ह्रस्वः लेख्यः, कथं ह्रस्वः लेख्यः, पुलुतः एवं लेखनीयं वा एवं लेखनीयं वा, अयं प्रश्नः भवति। तस्मात् पुलुतविधायकानि सूत्राणि सन्ति, यथा दूराद् धूते च। तत्र यदि ह्रस्वस्य तेन पुलुतं भवति तर्हि ह्रस्वात् परं थ्रि इति लेख्यं, दीर्घस्य पुलुतं भवति तर्हि दीर्घात् परं थ्रि इति लेख्यं। तेः पुलुतः क्रियते, आगच्छ कृष्ण, अत्र ह्रस्वः अकारः अस्ति, तस्यैव पुलुतविधानं कृतम् अस्ति, तर्हि कृष्ण इत्यत्र ह्रस्वकारात् परम् एव थ्रि इति लिख्यते, तत्र कृष्ण इति विलिख्य थ्रि इति न लिख्यते। एवं तत्रैव यदि तेन सूत्रेण क्वचित् दीर्घस्य स्थाने पुलुतविधानं कृतम् अस्ति तर्हि दीर्घात् परं लेख्यं। तस्मात् एवं छात्राणां प्रश्नः अस्ति, ह्रस्वात् परं लिखामः वा दीर्घात् परं वा लिखामः इति प्रश्नः भवति, किन्तु तथा न चिन्तनीयं। पुलुतविधायकानि सूत्राणि द्रष्टव्यानि, तेन कस्य पुलुतविधानं क्रियते इति द्रष्टव्यं। दीर्घस्य पुलुतविधानं तर्हि दीर्घात् परं थ्रि इति लिखन्तु, ह्रस्वस्य पुलुतविधानं तर्हि ह्रस्वात् परं लिखन्तु। एवम् अचां त्रयः भेदाः दर्शिताः। अधुना पुनः प्रकारान्तरेण भेदं दर्शयति। सप्रत्येकम् उदात्तादिभेदेन त्रिधा, स प्रत्येकम् उदात्तादिभेदेन त्रिधा। साहित्यस्य अर्थः लब्ध ह्रस्वादिसंज्ञकः,
यस्य ह्रस्व संज्ञा संजाता अस्ति, दीर्घ संज्ञा संजाता अस्ति, पुलुत संज्ञा संजाता अस्ति, तस्य अचः पुनः त्रयः भेदाः भवन्ति उदात्तादि भेदेन, अर्थात उदात्त अनुदात्त स्वरित एते त्रयः भेदाः सन्ति, उदात्तः अनुदात्तः स्वरितः। तस्मात् यस्य ह्रस्व संज्ञा भवति तस्यापि एते त्रयः भेदाः भवन्ति, यस्य दीर्घ संज्ञा भवति तस्यापि एते त्रयः भेदाः भवन्ति, यस्य पुलुत संज्ञा भवति तस्यापि एते त्रयः भेदाः भवन्ति। तर्हि अकारस्य ह्रस्व संज्ञा अस्ति अ, तस्य त्रयः भेदाः भवन्ति, ह्रस्वः अकारः उदात्तः अथवा अवर्णः, ह्रस्वः अवर्णः उदात्तः, ह्रस्वः अवर्णः अनुदात्तः, ह्रस्वः अवर्णः स्वरितः। दीर्घसंज्ञा अपि अस्ति तस्मात् दीर्घः अवर्णः उदात्तः, दीर्घः अवर्णः अनुदात्तः, दीर्घः अवर्णः स्वरितः। पुनः पुलुत्संज्ञा अपि अस्ति तस्मात् पुलुतः अवर्णः उदात्तः, पुलुतः अवर्णः अनुदात्तः, पुलुतः अवर्णः स्वरितः। एवम् अवर्णस्य नव भेदाः भवन्ति, तथैव इवर्णस्यापि नव भेदाः भविष्यन्ति, ह्रस्वः इवर्णः उदात्तः, ह्रस्वः इवर्णः अनुदात्तः, ह्रस्वः इवर्णः स्वरितः, दीर्घः इवर्णः उदात्तः, दीर्घः इवर्णः अनुदात्तः, दीर्घः इवर्णः स्वरितः। पुनः पुलुतः इवर्णः उदात्तः, पुलुतः इवर्णः अनुदात्तः, पुलुतः इवर्णः स्वरितः। एवम् इकारस्यापि नवभेदाः भवन्ति। तथैव उकारस्य अथवा उवर्णस्य, ऋवर्णस्य एतेषां चतुर्णाम् अवर्णस्य, इवर्णस्य, उवर्णस्य, ऋवर्णस्य च नव भेदाः भवन्ति। ऋवर्णस्य षड् भेदाः भवन्ति, कुतः लृवर्णः ह्रस्वः अस्ति अथवा पुलुतः अस्ति, दीर्घः नास्ति, तस्मात् दीर्घस्य त्रयः भेदाः तत्र न भवन्ति। एवं च ह्रस्वः लृवर्णः उदात्तः, ह्रस्वः लृवर्णः अनुदात्तः, ह्रस्वः लृवर्णः स्वरितः, दीर्घः नास्त्येव, पुलुतः लृवर्णः उदात्तः, पुलुतः लृवर्णः अनुदात्तः, पुलुतः लृवर्णः स्वरितः। एवं षड्भेदाः भवन्ति। तथैव एवर्णस्य, ऐवर्णस्य, ओवर्णस्य, औवर्णस्य च षट् षड्भेदाः भवन्ति। नव अजवर्णाः सन्ति, चतुर्णां नव नवभेदाः आ इ उ रि इति एतेषां चतुर्णां नव नव भेदाः भवन्ति। लृ ए ओ ऐ औ एतेषां पञ्चानां षड् षड् भेदाः भवन्ति। अधुना उदात्तादिभेदेन भेदाः दर्शिताः, किन्तु कः उदात्तः अस्ति, कः अनुदात्तः, कः स्वरितः इति प्रश्नः समुदेति। अतः अधुना क्रमेण उदात्तादिसंज्ञाविधायकानि सूत्राणि लिखति। उच्चैरुदात्तः, किं सूत्रमस्ति? उच्चैरुदात्तः इति सूत्रमस्ति।
उच्चै रुदात्तः। उच्चैः इति अव्ययपदम्, उदात्तः इति प्रथमान्तं पदम्। उच्चैः इति अव्ययपदम्, उदात्तः इति प्रथमान्तं पदम्। ऊकालोज्झ्रस्व दीर्घ पुलुतः इत्यस्मात् सूत्रात् अच् इति अनुवर्तते। किम् अनुवर्तते? अच्। एवं च सूत्रार्थः भवति उच्चैः अच् उदात्त संज्ञः स्यात्। उच्चैः अच् उदात्त संज्ञः स्यात्। उच्चैः अच् उदात्त संज्ञः स्यात्। अधुना उच्चैः इत्यस्य कोऽर्थः? अतः यदि कश्चित् वदति उच्चैः श्रूयमाणः अच् उदात्तसंज्ञः स्यात्। किमुच्यते? उच्चैः श्रूयमाणः अच् उदात्तसंज्ञः स्यात् इत्युच्यते। तर्हि कश्चित् दूरमस्ति, मया तु सामान्येनैव उच्चारणं कृतं, यः समीपे अस्ति सः उच्चैः शृणोति, दूरमस्ति सः तु उच्चैः न शृणोति। अथवा समीपे एव जनाः सन्ति किन्तु कस्यचित् कर्णे रोगादिकमस्ति, किञ्चित् बधिरः अस्ति, सः सम्यक्तया श्रोतुं न शक्नोति। तर्हि एकस्य कृते सः अचुदात्तः भविष्यति, एकस्य कृते अनुदात्तः भविष्यति। एवं क्लेशाः सन्ति। तस्मात् उच्चैः इत्यस्य कः अर्थः इति विचारणीयमस्ति। उच्चैः इति अव्ययमस्ति, अधिकरण शक्तिप्रधानम् अव्ययमस्ति। उच्चैः इत्यस्य अर्थः अस्ति ऊर्ध्वाधिकरणे। उच्चैः इत्यस्य कोऽर्थः? ऊर्ध्वाधिकरणे। ऊर्ध्वाधिकरणे कोऽर्थः? ऊर्ध्वाधिकरणे। उच्चैः इत्यस्य कोऽर्थः? ऊर्ध्वाधिकरणे। निष्पन्नः इति क्रियापदस्य अध्याहारः क्रियते। एवं च सूत्रार्थः भवति ऊर्ध्वाधिकरणे निष्पन्नः अच् उदात्तसंज्ञः भवति। ऊर्ध्वाधिकरणे निष्पन्नः अच् उदात्तसंज्ञः भवति। केषाम् ऊर्ध्वाधिकरणे इति प्रश्नः अस्ति। तर्हि वर्णानाम् उत्पत्तिः कुत्र भवति? तर्हि कण्ठादिस्थानेषु भवति। कण्ठादिस्थानेषु वर्णानाम् उत्पत्तिः भवति। एवं च
कंठादि स्थानानाम, कंठादि स्थानानाम ऊर्ध्वाधिकरणे नाम ऊर्ध्व भागे, कंठादि स्थानानि सन्ति तेषां कश्चित् अधो भागः अस्ति कश्चित् ऊर्ध्व भागः अस्ति, तस्मात् कंठादि स्थानानाम ऊर्ध्व भागे निष्पन्नः अच् उदात्त संज्ञः भवति इति सूत्रार्थः आगच्छति। कंठादि स्थानानाम ऊर्ध्व भागे निष्पन्नः अच् उदात्त संज्ञः स्यात्। कंठादि स्थानानाम ऊर्ध्वभागे निष्पन्नः अच् उदात्त संज्ञः स्यात् इति सूत्रात्। अस्य फलितार्थ कर्तनम् अस्ति कंठादिषु ऊर्ध्वभागेषु निष्पन्नः अच् कंठादिषु ऊर्ध्वभागेषु निष्पन्नः अच् कंठादीनां ऊर्ध्वभागे इति वा वदन्तु कंठादिषु ऊर्ध्वभागेषु इति वा वदन्तु समानः एव अर्थः अस्ति। कंठादिषु ऊर्ध्वभागेषु निष्पन्नः अच् उदात्त संज्ञः स्यात्। हाँ तदेव यथा अकारः कः अकारः अकारस्य उच्चारणं कुतः भवति तर्हि कंठस्य ऊर्ध्वभागे निष्पन्नः यः अकारः सः उदात्तः। इकारस्य उच्चारणं कुत्र भवति तर्हि तालुनः ऊर्ध्वभागे निष्पन्नः यः इकारः सः उदात्तः। उकारस्य उच्चारणं कुतः भवति कुत्र भवति ओष्ठेषु ओष्ठयोः तर्हि ओष्ठयोः ऊर्ध्वभागे निष्पन्नः यः उकारः सः उदात्तः। ऋकारस्य उच्चारणं कुत्र भवति मूर्ध्नि तस्मात् मूर्ध्नः ऊर्ध्वभागे निष्पन्नः ऋवर्णः उदात्तः। कः ऋकारः अनुदात्तः भवति तर्हि दन्तस्य ऊर्ध्वभागे निष्पन्नः ऋवर्णः लृवर्णः उदात्तः। एदयतोः कंठतालु तर्हि कंठतालुनः ऊर्ध्वभागे निष्पन्नः एकारः उदात्तः। कंठतालुनः ऊर्ध्वभागे निष्पन्नः ऐकारः उदात्तः। कंठोष्ठयोः ऊर्ध्वभागे निष्पन्नः ओकारः उदात्तः। कंठोष्ठयोः ऊर्ध्वभागे निष्पन्नः औकारः उदात्तः। एवं व्यवस्था अस्ति। अतः अतएव कंठादिषु कंठादीनाम इत्युक्तं नव कंठादि अतः यस्य वर्णस्य यद् उच्चारणस्थानम् अस्ति तस्य उच्चारणस्थानस्य ऊर्ध्वभागे यस्य अचः निष्पत्तिः भवति सः अच् उदात्तः भवति। अतः कंठे इकारस्य उच्चारणं नैव भवति। इकारस्य उच्चारणं कुत्र भवति तालुनि तर्हि तालुनः ऊर्ध्वभागे निष्पन्नः यः इकारः सः उदात्तः। एवं स्थितिः अस्ति।
अत्र एकम उदाहरणं दत्तमस्ति आ ए आ अयम आंग आंगः अकारः आ अस्ति आंग किमस्ति निपातः अस्ति निपातानां यः आदिः अच् भवति सः उदात्तः भवति यथा आ अस्ति अस्य आदिः अयमेव अस्ति तस्मात् आ किमस्ति उदात्तः अस्ति एवम् एकम् उदाहरणं दत्तमस्ति ए किम् उदाहरणं दत्तम् ए अयमपि अत्र एकारः यः अस्ति सः उदात्तः अस्ति कथम् उदात्तः अस्ति तर्हि तदर्थम् एका स्वतन्त्रा प्रक्रिया अस्ति स्वरवैदिकप्रक्रिया स्वरवैदिकप्रक्रिया चतुर्थखण्डे अस्ति तत्र आ केन सूत्रेण उदात्तः अस्ति ए इत्यत्र एकारः केन सूत्रेण उदात्तः तत्सर्वमपि वर्णितमस्ति तस्मात् तद् यदि कदाचित् पठिष्यामः चेत् पठिष्यामः एवमस्ति उदात्तस्य लेखनं कथं भवति वेदमन्त्रेषु उदात्तस्य उपरि किमपि चिह्नं न भवति अतः आ एवं लिख्यते चेत् अयम् उदात्तः अस्ति ए अत्रापि किमपि चिह्नं नास्ति तर्हि अयम् उदात्तः अस्ति लौकिके व्यवहारे तु एतेषां स्वराणां तथा प्रयोगः नास्ति किन्तु वैदिके व्यवहारे तु स्वराणां प्रयोगः भवति अत एव लौकिकभाषां वयं लिखामः चेत् कः उदात्तः कः अनुदात्तः इति तथा प्रयोजनं न भवति अतः वयं तथा न लिखामः किन्तु वैदिके व्यवहारेषु तु लिखामः अतः तत्र चिह्नं प्रदीयते तस्मात् आ अयम् उदात्तः अस्ति ए अयम् उदात्तः अस्ति उदात्तः भवति बालमनोरमायां तत्रैव सूत्रं दत्तमस्ति बालमनोरमायां तत्त्वबोधिन्य निपाता आद्युदात्ताः इदं सूत्रं प्रदत्तमस्ति तत्त्वबोधिन्यां प्रदत्तमस्ति अतः निपाताः आद्युदात्ताः अत्र अस्मिन् पत्रे पश्यतु दृष्टवान् निपाता आद्युदात्ताः निपाताः आद्युदात्ताः भवन्ति आ अयं निपातः अस्ति एवमेव सु प्र परा प्र इत्यत्र किं भविष्यति प्रथम प्र इत्यत्र एकः एव आ अस्ति सः उदात्तः भविष्यति परा प्र परा तत्र पकारस्य यः अकारः अस्ति सः उदात्तः भवति अप् एकः एव अस्ति अप् सम् अनु अत्र प्रथमः उदात्तः भविष्यति हा तस्मात् येषां निपातसंज्ञा अस्ति येषां निपातसंज्ञा अस्ति तेषां यः आदिः अच् भवति आदिः सः उदात्तः भवति एवं स्थितिः अस्ति अधुना अनुदात्तः कः अस्ति तदर्थं सूत्रमस्ति नीचैरनुदात्तः
नीचै रनुदात्तः इति सूत्रम् अस्ति। नीचैर अनुदात्तः, नीचैः इति अव्ययपदम्, अनुदात्तः इति प्रथमान्तं पदम्, अत्र अच् इति अनुवर्तते। किम् अनुवर्तते? अच्। कहा अर्थ नीचैः अच् अनुदात्त संज्ञः भवति। नीचैः नीचैः अच् अनुदात्त संज्ञः भवति, संज्ञः स्यात्। नीचैः अच् अनुदात्त संज्ञः स्यात्। नीचैः इदमपि अधिकरण शक्ति प्रधानम् अव्ययम् अस्ति। नीचैः इत्यस्य अर्थः अस्ति अधो भागे। नीचैः इत्यस्य कोऽर्थः? अधो भागे। एवं च अधोभागे निष्पन्नः अच् अनुदात्त संज्ञः भवति। अधोभागे निष्पन्नः अच् अनुदात्त संज्ञः भवति। केषाम् अधोभागे? तर्हि कंठादि स्थानानां। कंठादि स्थानानां अधोभागे निष्पन्नः अच् अनुदात्त संज्ञः भवति। कंठादि स्थानानाम् अधोभागे निष्पन्नः अच् अनुदात्त संज्ञः भवति। अथवा कंठादिषु स्थानेषु अधोभागेषु निष्पन्नः अच् अनुदात्त संज्ञः स्यात्। कंठादीनाम् अधोभागे निष्पन्नः अच् अनुदात्त संज्ञः स्यात्। कंठादीनाम् अधोभागे निष्पन्नः अच् अनुदात्त संज्ञः स्यात् इति सूत्रार्थः। तस्मात् कंठस्य अधोभागे निष्पन्नः यः अवर्णः सः उदात्तः भवति। कंठस्य अधोभागे निष्पन्नः यः अवर्णः सः अनुदात्तः भवति। तालुनः अधोभागे निष्पन्नः यः इवर्णः सः अनुदात्तः भवति। ओष्ठयोः अधोभागे निष्पन्नः यः उवर्णः सः अनुदात्तः भवति। मूर्धनः अधोभागे निष्पन्नः यः ऋवर्णः सः अनुदात्तः भवति। दन्तानाम् अधोभागे निष्पन्नः यः लृवर्णः सः अनुदात्तः भवति। कण्ठतालुनः अधोभागे निष्पन्नः यः एकारः सः अनुदात्तः भवति।
एवमेव कंठतालुनः अधोभागे निष्पन्नः यः अयवर्णः सः अनुदात्तः भवति। कंठोष्ठयोः अधोभागे निष्पन्नः यः ओकारः सः अनुदात्तः भवति। एवमेव कंठोष्ठयोः अधोभागे निष्पन्नः यः औकारः सः अपि अनुदात्तः भवति। एवं स्थितिः अस्ति। यथा अर्वांग इति एकम उदाहरणम अत्र दत्तम अस्ति। अर्वांग अत्र पश्यन्तु अकारस्य अधः रेखा प्रदत्ता अस्ति। इयं रेखा अनुदात्तस्य सूचिका अस्ति। अस्य अकारस्य कथम अनुदात्तत्वं? तर्हि बहुविधं वर्णनम् अस्ति अस्य, किन्तु सामान्येन किम् अस्ति, अर्वांग इति अभ्युत्पन्नं प्रातिपदिकम् अस्ति, अभिमुखवाची, अभिमुखम् इत्यर्थः। अर्वांग इति अभ्युत्पन्नं प्रातिपदिकम् अस्ति। प्रातिपदिकं सामान्येन अन्तोदात्तं भवति। प्रातिपदिकस्य यः अन्त्यः अच् भवति सः उदात्तः भवति। तर्हि अर्वांग इत्यस्य अन्त्यः अच् कः अस्ति? अयम् उदात्तः अस्ति। तर्हि आदौ उदात्तः कः अस्ति इति द्रष्टव्यं भवति, ततः परम् अवशिष्टं यद्भवति सः अनुदात्तः भवति। एकं सूत्रमस्ति, अनुदात्तं पदम् एकवर्जम्। अनुदात्तं पदम् एकवर्जम्। उदात्तं विहाय अन्यः यः अच् भवति सः अनुदात्तः भवति। तर्हि अयं यः आकारः अस्ति सः उदात्तः अस्ति। अधुना अवशिष्टः अस्ति अयं, सः अनुदात्तः भवति। न सर्वे नाम सामान्येन उक्तमस्ति, स्वरस्य काचित् महती प्रक्रिया अस्ति, तत् सामान्येन इदमस्ति, तस्य पुनः बाधकं किमपि भविष्यति। अत्र एवं चिन्तयतु, द्वौ वज्वर्णौ, प्रातिपदिकस्य अन्त्यः यः अच् सः उदात्तः भवति, तस्मात् अयम् उदात्तः सञ्जातः। अधुना एकः अवशिष्टः अस्ति सः अनुदात्तः भवति। अन्यत्र काचित् भिन्ना प्रक्रिया भवितुमर्हति। तत्र यदि भवान् इको यणचि, एकः स्थाने यण स्यात् अचि परे, इदमेव सूत्रं भवद्भिः पठितम्। अधुना श्री ईशः अत्रापि भवान् यणादेशं करिष्यति न वा? किन्तु तत्र तु यणादेशः न भवति। किन्तु भवान् आद् अकः सवर्णे दीर्घः इति सूत्रं न पठितवान्, तयोः बाध्यबाधकभावं न जानाति, तर्हि क्लेशः। अतः तत् मया सामान्येन अत्र उक्तमस्ति, यत् अत्र क्वचित् तस्य पुनः बाधा सम्भवति, एवं बहुविधा प्रक्रिया अस्ति। अधुना अत्र कथम् अयम् अनुदात्तः अस्ति इति मया सामान्येन उक्तम्। एवम् अनुदात्तः कः भवति इति अस्माभिः पठितम्। अधुना स्वरितः कः? तदर्थं सूत्रमस्ति, समाहारः स्वरितः। समाहारः स्वरितः इति सूत्रमस्ति।
समाहारः इति प्रथमान्तं पदं स्वरितः इति अत्र अच् इति अनुवर्तते किम् अनुवर्तते ततश्च सूत्रार्थः भवति समाहारः अच् स्वरित संज्ञः स्यात् समाहारः अच् स्वरित संज्ञः स्यात् समाहारः अच् स्वरित संज्ञः स्यात् अधुना कयोः समाहारः तर्हि उदात्तत्व अनुदात्तत्वयोः समाहारः यत्र यस्मिन् अचि उदात्तत्वमपि अस्ति अनुदात्तत्वमपि अस्ति एकस्मिन् धर्मिणि धर्मद्वयं सम्भवति यथा भवति पुत्रत्वमपि अस्ति भ्रातृत्वमपि अस्ति तथैव कश्चित् तथा अस्ति यत्र उदात्तत्वमपि अस्ति अनुदात्तत्वमपि अस्ति सः अच् स्वरितः भवति उदात्तत्वानुदात्तत्वयोः समाहारभूतः यः अच् भवति सः स्वरितः भवति उदात्तत्वानुदात्तत्वयोः समाहारभूतः यः अच् भवति सः स्वरितः भवति उदात्तत्वानुदात्तत्वे वर्णधर्मौ समाह्रियेते यस्मिन् सोच् स्वरितसंज्ञः स्यात् समाहारः अच् स्वरितसंज्ञः भवति कयोः समाहारः तर्हि उदात्तत्वानुदात्तत्वयोः समाहारः एवं उदात्तत्वम् अनुदात्तत्वं कस्य धर्मः अस्ति वर्णस्य तो वर्णस्य वर्णधर्मौ यौ वर्णानां यः उदात्तत्वधर्मः अस्ति अथ च अनुदात्तत्वधर्मः अस्ति तस्य धर्मस्य कस्मिंश्चित् एकस्मिन् अचि समुच्चयः सञ्जातः अस्ति सः अच् स्वरितः इत्युच्यते किन्तु द्वयोः श्रवणं न भवति प्रतीतिः कस्यचित् एकस्यैव भवति स्वरिते उदात्तत्वमपि भवति अनुदात्तत्वमपि भवति किन्तु प्रतीतिः उदात्तत्वस्य वा भवति अनुदात्तत्वस्य वा भवति द्वयोः अपि प्रतीतिः न भवति एवं स्थितिः अस्ति अधुना स्वरिते उदात्तत्वमपि अस्ति अनुदात्तत्वमपि अस्ति तर्हि प्रश्नः भवति कियान् भागः उदात्तः अस्ति कियान् भागः अनुदात्तः अस्ति अयं प्रश्नः भविष्यति न वा यथा पूर्वभागः उदात्तः परभागः अनुदात्तः वा परभागः उदात्तः पूर्वभागः अनुदात्तः वा कियान् भागः उदात्तः कियान् भागः अनुदात्तः इत्येते प्रश्नाः भविष्यन्ति अतः तस्य प्रश्नस्य समाधानाय सूत्रमाह तस्यादित उदात्त मर्ध ह्रस्वम् किं सूत्रमस्ति तस्यादित उदात्त मर्ध ह्रस्वम् उदात्त मर्ध ह्रस्वम् अत्र
तस्य इति षष्ठ्यन्तं पदम्, आदितः इदम् अव्ययपदम्, उदात्तम् इति प्रथमान्तं पदम्, अर्धह्रस्वम् इति अर्धह्रस्वम्। ह्रस्वस्य अर्धम् इति अर्धह्रस्वम्। अर्धम् नपुंसकम् इति सूत्रेण अत्र समासः अस्ति। षष्ठी तत्पुरुषः नास्ति, एकदेशी तत्पुरुषः। ह्रस्वस्य अर्धम् इति अर्धह्रस्वम्। किंतु अत्र ह्रस्वग्रहणम् अविवक्षितम्, ह्रस्वग्रहणम् अविवक्षितम्। अस्य अर्धम् इत्येव अर्थः, कः अर्थः? अर्धम्। एवं च आदितः इत्यस्य कः अर्थः अस्ति? आदौ। आदितः इत्यस्य कः अर्थः? आदौ इत्यर्थः। तस्य इत्यस्य अर्थः स्वरितस्य, कः अर्थः? स्वरितस्य। एवं च सूत्रार्थः भवति स्वरितस्य, स्वरितस्य आदौ अर्धम् उदात्तं भवति। स्वरितस्य आदौ अर्धम् उदात्तं स्यात्। स्वरितस्य आदौ अर्धम् उदात्तं स्यात्। नाम यदि ह्रस्वः अच् उदात्तः अस्ति तर्हि आद्या या अर्धमात्रा अस्ति सा उदात्ता भवति। ह्रस्वे एकमात्रा भवति तर्हि प्रथमा अर्धमात्रा उदात्ता, अपरा अर्धमात्रा अनुदात्ता। दीर्घे मात्रा द्वयं भवति तर्हि प्रथमा एकमात्रा उदात्ता, अपरा एकमात्रा अनुदात्ता। पुलुते, पुलुते मात्रात्रयं भवति तर्हि प्रथमा सार्धैकमात्रा उदात्ता, अपरा सार्धैकमात्रा अनुदात्ता। एवं व्यवस्था अस्ति। ह्रस्वे प्रथमा अर्धमात्रा उदात्ता, द्वितीया अर्धमात्रा अनुदात्ता। दीर्घे प्रथमा एकमात्रा उदात्ता, द्वितीया एकमात्रा अनुदात्ता। पुलुते प्रथमा सार्धमात्रा उदात्ता, द्वितीया सार्धमात्रा सार्धैकमात्रा। एवं व्यवस्था अस्ति। भट्टोजीदीक्षितानुसारं चिन्तयामः तर्हि अत्र नागेशभट्टानां भिन्नं मतमस्ति। तेषां नये अर्धह्रस्वम् इत्यस्य अर्थः अस्ति अर्धमात्रा। अर्धह्रस्वम् इत्यस्य कः अर्थः अस्ति? अर्धमात्रा। नागेशमते तस्मात् नागेशभट्टमते किं भवति? अर्धमात्रा एव उदात्ता भवति। तर्हि ह्रस्वे आदि प्रथमा अर्धमात्रा उदात्ता, अवशिष्टा अर्धमात्रा अनुदात्ता। दीर्घे
प्रथमा अर्धमात्रा उदात्ता, अवशिष्टा सार्धिक मात्रा अनुदात्ता। दीर्घे किमस्ति मात्रा द्वयमस्ति, तर्हि अर्धमात्रा एव उदात्ता, तर्हि अवशिष्टं किमस्ति? तर्हि एकाएका नास्ति। नागेश भट्ट नये केवलम अर्धमात्रा एव उदात्ता भवति, ह्रस्वे अपि अर्धमात्रा एव उदात्ता, दीर्घे अपि अर्धमात्रा एव उदात्ता, पुलुते अपि अर्धमात्रा एव उदात्ता। ठीक, तस्मात्, हाँ, ह्रस्वे अर्धमात्रा उदात्ता, अर्धमात्रा अनुदात्ता, पुलुते अर्धमात्रा उदात्ता, सार्धिक मात्रा अनुदात्ता, दीर्घे दीर्घे अर्धमात्रा उदात्ता, सार्धिक मात्रा अनुदात्ता। अरे भाई, मात्रा द्वयम् अस्ति ना, मात्रा द्वयम् अस्ति, यदि अर्धमात्रा एव स्वीकृता, अर्धमात्रा तर्हि किम् अवशिष्टम्? हाँ, पुलुते अर्धमात्रा उदात्ता, सार्ध द्विमात्रा अनुदात्ता, एवं कारणं तैः अर्धह्रस्वम् इत्यस्य अर्धमात्रा इत्यर्थः कृतः। अवगतम्? तस्मात् एवं व्यवस्था अस्ति। समाहारः स्वरितः उदात्तत्वानुदात्तत्वे वर्णधर्मौ समाह्रियेते यस्मिन् सोच स्वरित संज्ञः स्यात्। अधुना स्वरिते उदात्तत्वमपि अस्ति, अनुदात्तत्वमपि अस्ति, तर्हि कः भागः उदात्तः, कः अभागः अनुदात्तः इति प्रश्नः भवति। तदर्थं सूत्रमस्ति तस्यादित उदात्तमर्धह्रस्वम्। तस्यादित उदात्तमर्धह्रस्वम्। ह्रस्वग्रहणम् अतन्त्रम्, भट्टोजी दीक्षितः वदति ह्रस्वग्रहणम् अतन्त्रम्। अतन्त्रम् इत्यस्य अर्थः अविवक्षितम्। अत्र ह्रस्वशब्दस्य कः कोऽपि अर्थः नास्ति, ह्रस्वशब्दस्य कोऽपि अर्थः अर्धम् इत्येव अर्थः, अर्धह्रस्वम् इत्यस्य अर्थः केवलम् अर्धम्, ह्रस्वम् इत्यस्य अर्थः एव नास्ति, तर्हि अर्ध इत्येव अर्थः। तस्मात् भट्टोजी दीक्षित नयकः अर्थः भवति ह्रस्वस्य आदौ अर्धम् उदात्तं भवति, स्वरितस्य आदौ अर्धम् उदात्तं भवति, नाम अर्धभागः उदात्तः भवति। तर्हि ह्रस्वस्य अर्धभागः कः भवति? अर्धमात्रा। तर्हि ह्रस्वे अर्धमात्रा उदात्ता भविष्यति। दीर्घस्य अर्धभागः कः? एकमात्रा। तर्हि एकमात्रा उदात्ता भविष्यति। पुल्लुतस्य अर्धभागः कः अस्ति? सार्धैकमात्रा। तस्मात् सार्धैकमात्रा उदात्ता भविष्यति। किन्तु नागेशभट्टानां भिन्नं मतम् अस्ति, तेषां नये अर्धह्रस्वम् इत्यस्य अर्धमात्रा इत्यर्थः। कुत्र? न अतन्त्रम्, अर्धह्रस्वम् इति शब्दः अर्धमात्रायां रूढः, ते वदन्ति। हा, अर्धह्रस्वम् इति शब्दः अर्धमात्रायां रूढः इति ते वदन्ति। तस्मात् अर्धह्रस्वम् इत्यस्य अर्थः अर्धमात्रा, एवं च स्वरितस्य आदौ अर्धमात्रा उदात्ता भवति, स्वरितस्य आदौ अर्धमात्रा उदात्ता भवति। तद्ह्रस्वः वा भवतु, दीर्घः वा भवतु, पुलुतः वा भवतु, सर्वदा अर्धमात्रा एव उदात्ता भविष्यति, एवं व्यवस्था अस्ति। अविवक्षितं नाम अर्थरहितं। किम्? अर्थरहितम् इत्यर्थः। किन्तु द्वयोः अपि श्रवणं न भवति, द्वयोः अपि श्रवणं न भवति। श्रवणं कस्यचित् एकस्यैव भवति, उदात्तत्वस्य वा उदात्तत्वस्य अनुदात्तत्वस्य वा, द्वयोः अपि श्रवणं न भवति। हा, नियमः अस्ति, तद् नियमं दर्शयति। तस्य च उदात्तस्वरितपरत्वे श्रवणं स्पष्टं, तस्य च
तस्य नाम अनुदात्तत्वस्य, पंक्ति अस्ति ना, तस्य च उदात्त स्वरित परत्वे श्रवणम स्पष्टम। स्वरितात् परम यदि उदात्त वर्णः आगच्छति, स्वरितात् परम यदि एवं अस्ति, क्वा भूस्वाहा एवं अस्ति। शतचक्रम शतचक्रम यो हिया शतचक्रम यो हिया एवं पश्यन्तु। क्वा भूस्वाह इत्यत्र, क्वा इत्यत्र यः आकारः अस्ति ह्रस्वः आकारः सः स्वरितः अस्ति। क्वा इत्यत्र आकारः कः अस्ति? स्वरितः अस्ति। कथं स्वरितः अस्ति? तर्हि एकं सूत्रमस्ति तित् स्वरितम्, तित् स्वरितम् इति सूत्रमस्ति। तित्स्वरितम् इति सूत्रेण अयम् अकारः स्वरितः अस्ति। अत्र यः ओकारः अस्ति सः उदात्तः अस्ति। किमस्ति तो स्वरितात् परः यदि उदात्तः भवति, स्वरितात् परः यदि उदात्तः भवति तर्हि स्वरिते यः अनुदात्तभागः तस्य स्पष्टं प्रतिपत्तिः भवति। तस्य च उदात्त स्वरित परत्वे श्रवणम् स्पष्टम्। तस्य नाम स्वरिते यः अनुदात्त भागः अस्ति तस्य अनुदात्त भागस्य स्वरित परत्वे अथवा उदात्त परत्वे श्रवणं भवति। अर्थात् स्वरितात् परः यदि उदात्त वर्णः आगच्छति तर्हि स्वरिते उदात्त भाग अनुदात्त भागस्य प्रतीतिः भवति, अथवा स्वरितवर्णः आगच्छति चेत् अनुदात्तभागस्य प्रतीतिः भवति। अत्र अयम् अकारः स्वरितः अस्ति, तस्मात् परः कः अस्ति? ओकारः, सः उदात्तः अस्ति। अतः अत्र उदात्तपरत्वम् अस्ति, अतः अत्र अनुदात्तभागस्य श्रवणं भविष्यति। अत्र पश्यन्तु एराः किमस्ति? एराः अत्रापि ए इत्यत्र यः एकारः अस्ति सः स्वरितः अस्ति, और राह इत्यत्र यः आकारः अस्ति सः उदात्तः अस्ति। तस्मात् अत्रापि उदात्तपरत्वम् अस्ति, अतः अत्रापि अनुदात्तभागस्य सर्वणं भविष्यति। अधुना यो ह्यः, अत्र यः ओकारः अस्ति सः स्वरितः अस्ति, ह्यः इत्यत्र यः अकारः अस्ति सोपि स्वरितः अस्ति,
अतः अत्र स्वरित परत्वम् अस्ति, अतः अत्रापि अनुदात्त भागस्य श्रवणं भविष्यति। यत्र स्वरितात् परः स्वरितः न भवति अथवा उदात्तः न भवति तत्र अनुदात्त भागस्य श्रवणं न भवति। स्वरितात् परः यदि अनुदात्तः अस्ति, स्वरितात् परः तदा उदात्त भागस्य श्रवणं भवति। स्वरितात् परः यदि स्वरितः तिष्ठति चेत् अनुदात्त भागस्य श्रवणं भवति। हाँ, स्वरितात् परः यदि उदात्तः भवति चेत् स्वरिते अनुदात्त भागस्य श्रवणं भवति, किंतु स्वरितात् परः अनुदात्तः भवति चेत् स्वरिते अनुदात्त भागस्य श्रवणं न भवति अपितु उदात्तस्य श्रवणं भवति। स्वरित आदौ स्वरितवर्णः अस्ति, ततः परं पुनः स्वरितवर्णः अस्ति, तर्हि प्रथमः यः स्वरितवर्णः तत्र अनुदात्तत्वस्य श्रवणं भविष्यति। यथा अयं यः आ अस्ति सः स्वरितः अस्ति, तस्मात् परम् उदात्तवर्णः भवेत् अथवा स्वरितवर्णः भवेत्, अत्र ओकारः उदात्तः अस्ति, तर्हि यत्र स्वरितात् परः उदात्तः भवति, स्वरितात् परः तत्र स्वरिते अनुदात्तभागस्य श्रवणं भवति, अतः अत्र अनुदात्तत्वस्य प्रतीतिः भविष्यति। अथवा स्वरितात् परः स्वरितः भवेत् चेदपि अनुदात्तभागस्य प्रतीतिः भवति, यथा अत्र स्वरितात् परः स्वरितः अस्ति, अयमपि स्वरितः अस्ति, अयमपि स्वरितः अस्ति, हा उच्यते, तस्मात् अत्र अनुदात्तत्वस्य श्रवणं भविष्यति। अत्र स्वरितात् परः उदात्तः अस्ति, अतः अत्रापि अनुदात्तत्वस्य प्रतीतिः भवति, किन्तु स्वरितात् परः यदि अनुदात्तः अस्ति चेत् उदात्तत्वस्य प्रतीतिः भवति, अनुदात्तः उदात्तत्वस्य प्रतीतिः। तदेव लिखति, ग्रन्थं पश्यन्तु, तस्य च उदात्तस्वरितपरत्वे श्रवणं स्पष्टम्, अन्यत्र तु उदात्तस्वरितिः, यत्र उदात्तपरत्वमपि नास्ति स्वरितपरत्वमपि नास्ति, तर्हि किं परत्वं, तर्हि अनुदात्तपरत्वं भवेत्। इदं प्रातिशाख्ये प्रसिद्धमस्ति, उदाहरणानि वदति, क्वा वोस्वाः रथानान्न येराः शतचक्रं यो ह्यः इत्यादिषु अनुदात्तः, अग्निमीले इत्यादौ उदात्तस्वृतिः, अग्निमीले इत्यादौ उदात्तस्वृतिः भवति। सा नवविधोऽपि प्रत्येकम् अनुनासिका ननुनासिकत्वाभ्यां द्विधा। अधुना चतुर्णां वर्णानां कति भेदाः सञ्जाताः सन्ति, नव, आ इ उ रि एतेषां चतुर्णां वर्णानां नव नव भेदाः सञ्जाताः सन्ति, ए ऐ ओ औ एतेषां च रि लृ ए ओ ऐ औ लृ ए ओ ऐ औ एतेषां पञ्चानां वर्णानां षड् षड् भेदाः सञ्जाताः सन्ति, एवं व्यवस्था अस्ति। तर्हि सः प्रत्येकं यस्य नवभेदाः सञ्जाताः सन्ति तेषां समेषामपि द्वौ द्वौ भेदौ भवतः, उदात्तस्यापि द्वौ भेदौ भवतः, अनुदात्तस्यापि द्वौ भेदौ भवतः, त्वरितस्यापि द्वौ भेदौ भवतः। तो सा नवविधोऽपि प्रत्येकम् अनुनासिका ननुनासिकत्वाभ्यां द्विधा। एवं च यस्य अचः नवभेदाः सन्ति तस्य अष्टादशभेदाः भवन्ति, यस्य च षड्भेदाः सन्ति तस्य द्वादशभेदाः भवन्ति, यथा अवर्णस्य नवभेदाः सन्ति तस्य अष्टादशभेदाः भविष्यन्ति, यथा ह्रस्वः
अवर्णः उदात्तः अनुनासिकः, ह्रस्वः अवर्णः उदात्तः अननुनासिकः, ह्रस्वः अवर्णः अनुदात्तः अनुनासिकः, ह्रस्वः अवर्णः अनुदात्तः अननुनासिकः, ह्रस्वः अवर्णः स्वरितः अनुनासिकः, ह्रस्वः अवर्णः स्वरितः अननुनासिकः, तथैव दीर्घः अवर्णः उदात्तः अनुनासिकः, दीर्घः अवर्णः उदात्तः अननुनासिकः, दीर्घः अवर्णः अनुदात्तः अनुनासिकः, दीर्घः अवर्णः अनुदात्तः अननुनासिकः, दीर्घः अवर्णः स्वरितः अनुनासिकः, दीर्घः अवर्णः स्वरितः अननुनासिकः, एवमेव पुलुतः अवर्णः उदात्तः अनुनासिकः, पुलुतः अवर्णः उदात्तः अननुनासिकः, पुलुतः अवर्णः पुलुतः अवर्णः अनुदात्तः अनुनासिकः, पुलुतः अवर्णः अनुदात्तः अननुनासिकः, पुलुतः अवर्णः स्वरितः अनुनासिकः, पुलुतः अवर्णः स्वरितः अननुनासिकः, एवम् अष्टादश भेदाः भवन्ति। एवं लेखनीयमस्ति चेत् अयं ह्रस्वः अवर्णः उदात्तः अनुनासिकः अस्ति, हरि अननुनासिकः, अयं किमस्ति, ह्रस्वः अस्ति, अवर्णः अस्ति, उदात्तः अस्ति, पुनः अनुनासिकः अस्ति, अयं ह्रस्वः अस्ति, अवर्णः अस्ति, उदात्तः अस्ति, अननुनासिकः अस्ति, अयं ह्रस्वः अस्ति, अवर्णः अस्ति, अनुदात्तः अस्ति, पुनः अनुनासिकः अस्ति, पुनः अयं ह्रस्वः, अवर्णः, अनुदात्तः, अननुनासिकः अस्ति, अयं ह्रस्वः, अवर्णः, स्वरितः, अनुनासिकः अस्ति, अयं ह्रस्वः, अवर्णः, स्वरितः, अननुनासिकः अस्ति, पुनः अयं दीर्घः, अवर्णः, उदात्तः, अनुनासिकः अस्ति, अयं दीर्घः, अवर्णः, उदात्तः, अननुनासिकः अस्ति, अयं दीर्घः, अवर्णः, अनुदात्तः, अनुनासिकः अस्ति, अयं दीर्घः, अवर्णः, अनुदात्तः, अननुनासिकः अस्ति, अयं दीर्घः, अवर्णः, स्वरितः, अनुनासिकः अस्ति, अयं दीर्घः, अवर्णः, स्वरितः, अननुनासिकः अस्ति, एवमेव एवं लिखन्तु, अयं पुलुतः, अवर्णः, उदात्तः, अनुनासिकः अस्ति, अयं पुलुतः, अवर्णः, उदात्तः, अननुनासिकः अस्ति।
अयम पुलुतः अवर्णः अनुदात्तः अनुनासिकः अस्ति। अयम पुलुतः अवर्णः अनुदात्तः अननुनासिकः अस्ति। अयम पुलुतः अवर्णः स्वरितः अनुनासिकः अस्ति। अयञ्च पुलुतः अवर्णः स्वरितः अननुनासिकः अस्ति। एवं अष्टादश भेदाः अवर्णस्य भवन्ति। एवमेव इवर्णस्य, एवमेव उवर्णस्य, एवमेव ऋवर्णस्य च भवन्ति। दृवर्णस्य द्वादश भेदाः ये भवन्ति। दीर्घस्य षड् भेदाः तत्र न भविष्यन्ति। एवमेव ऐकारस्य, औकारस्य, औकारस्य, ऐका एकारस्य, ऐकारस्य, ओकारस्य, औकारस्य च द्वादश द्वादश भेदाः भवन्ति। सा नवविधोपि प्रत्येकम् अनुनासिका ननुनासिकत्वाभ्यां द्विधा, एवं स्थितिः अस्ति। अधुना अनुनासिकः कः भवति, अननुनासिकः कः भवति इति प्रतिपादयितुं सूत्रं लिखति, मुखनासिका वचनोनुनासिकः। किमस्ति सूत्रम्? मुखनासिका वचनोनुनासिका। मुख नासिका वचनोनुनासिका किम सूत्रमस्ति? मुख नासिका वचनोनुनासिकः। मुख नासिका वचनोनुनासिकः। अत्र मुख नासिका इति प्रथमान्तं पदं, वचनः इति प्रथमान्तं पदम्, अनुनासिकः इति प्रथमान्तं पदम्। मुखनासिका वचनः, मुखनासिका ना ना। कहाँ से लिख दे? मुख नासिका वचन, मुख नासिका वचन, मुख नासिका वचन इति प्रथमान्तं पदम्, अनुनासिकः इति प्रथमान्तं पदम्। एवं च कः अर्थः भविष्यति? मुखनासिकावचनः अनुनासिकसंज्ञः स्यात्। मुखनासिकावचनः अनुनासिकसंज्ञः स्यात् इत्यर्थः भवति। अधुना मुखनासिकावचनः इत्यस्य कः अर्थः इति चिन्तनीयमस्ति। मुखनासिकावचनः इत्यस्य कः अर्थः?
तरी मुखनासिका वचन इत्यत्र समासः कः अस्ति इति वयं चिन्तयामः। तर्हि आदौ वचनः इत्यस्य कः अर्थः? तर्हि अत्र वच् धातु अस्ति व्यक्तायां वाचि, तस्मात् ल्युट् प्रत्यये कृते सति वचनः इति शब्दः निष्पद्यते। ल्युट् ल्युट् लिट् न लुट् वच धातोः लुट् प्रत्यये ल्युट् ल्युट् वच धातोः ल्युट् प्रत्यये कृते वचनः इति शब्दः निष्पद्यते। कृत्यल्युटो बहुलं, कृत्यल्युटो बहुलं वच धातोः कृत्यल्युटो बहुलं इति सूत्रेण ल्युट् प्रत्यये कृते सति वचनः इति शब्दः निष्पद्यते। अत्र कर्मणि ल्युट् प्रत्ययः अस्ति, कस्मिन् अर्थे अस्ति? कर्मणि। तस्मात् वचनः इत्यस्य अर्थः अस्ति उच्यते, उच्यते असौ वचनः, अस्य च उच्चार्यमाणः इत्यर्थः। उच्चार्यमाणः कः अर्थः? उच्चार्यमाणः। वर्णस्य विशेषणमस्ति वर्णः, तस्मात् पुल् न विपरिणामं कृत्वा न, कर्मणि यदा प्रत्ययः भवति अथवा कर्तरी प्रत्ययः भवति चेत् सः त्रिषु लिङ्गेषु भवति, भावे भवति चेत् नपुंसकलिङ्गे भवति। तस्मात् उच्चार्यमाणः वर्णः, उच्चार्यमाणः वर्णः पुल्लिङ्गः अस्ति, तस्मात् वचनः अयमपि पुल्लिङ्गः अस्ति। ठीक है। तदनन्तरं मुखेन सहिता इति, मुखेन सहिता इति मुख सहिता, मुखेन सहिता इति मुख सहिता, मुखेन सहिता इति मुख सहिता, तदनन्तरं मुख सहिता च सा नासिका, इति मुख नासिका, मुखेन सहिता इति मुख सहिता, मुख सहिता च सा नासिका इति मुख नासिका, शाक पार्थिवादीनां सिद्धये उत्तरपद लोपस्योपसंख्यानम् इति वार्तिकेन सहित शब्दस्य लोपः संजातः अस्ति। एवं च मुखनासिका इत्यस्य अर्थः कः अस्ति? मुखसहितनासिका, मुखसहितनासिका। पुनः उच्चारणस्य करणम् अस्ति मुखमपि नासिका अपि, तस्मात् मुखनासिका अत्र करणे तृतीया विभक्तिः भवति, तेन मुखनासिकया वचनः इति स्थितिः भवति। का स्थितिः भवति? मुखनासिकया वचनः, मुखनासिकया वचनः इति विग्रहे कर्तृकरणे कृता बहुलं। किं सूत्रमस्ति? कर्तृकरणे कर्तृतृतीयान्तं करणतृतीयान्तं च सुबन्तं कृदन्तेन सह समाससंज्ञं भवति। एवं च मुखनासिकया वचनः इति विग्रहे
अत्र समासः भवति। मुख नासिकया वचनः इति मुख नासिका वचनः मुख नासिकया वचनः इति मुख नासिका वचनः मुखनासिकया वचनः इत्यस्य कः अर्थः मुख सहित नासिकया उच्चार्यमाणः मुख सहित नासिकया उच्चार्यमाणः एवं च सूत्रार्थः भवति मुख सहित नासिकया कया उच्चार्य माणः वर्णः अनुनासिक संज्ञा स्यात्। मुख सहित नासिकया उच्चार्यमाणः वर्णः अनुनासिक संज्ञा स्यात्। Hey.